ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तप्रकरणं पठन्तः स्मः। तिङन्तप्रकरणस्य अवान्तरप्रकरणं तुदादिप्रकरणं गतपाठे सम्पन्नतां गतम्। तत्र लिप उपदेः इत्यस्य धातोः लुट आरभ्य रूपाणि, किञ्च शिचक्षरणे, कृतिछेदने, खिदपरिखाते, पिशि अवयवे इत्यादीनां च धातूनां रूपाणि अस्माभिः गतपाठे साधितानि उक्तानि। एवञ्च अयं गणः प्रकरणं च सम्पन्नतां गतं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। कृतिछेदन इति त्वं श्वीदत इत्येतदर्थं वस्तुतः इदित्वम् इति न ईदित्वम् इति तत्र ईकारः योजनीयः। गतपाठे वयं परिष्कारः वक्तव्यः आसीत्, भवतु। अस्तु, ईदित्वं श्वीदितो निष्ठायाम् इत्येतदर्थं सेसिचि इति वेडिति मत्वा आह कर्तिष्यति कर्त्स्यति इति पिशि अवयवे इति अवयवक्रियायामित्यर्थः रूपाणि पिंशत्विति प्रकाशयत् इत्यर्थः इति एतावत् पर्यन्तश्च भागः गतपाठे अस्माभिः व्याख्यायाः अपि दृष्टः। प्रकरणं च सम्पन्नम्। अधुना तावत् अग्रिमस्य प्रकरणस्य आरम्भः भवति। तत्र मूले उच्यते अथ तिङन्ते रुधादिप्रकरणम्। व्याख्याता तु कथयति अथ श्नं विकरणा धातवो निरूप्यन्ते। तादृशाः धातवः येषां धातूनां श्नम् इति विकरणं भवति, ते धातवः अधुना निरूप्यन्ते। प्राक्तनप्रकरणानाम् अपेक्षया इदं प्रकरणं लघीयः भवति, तथा दीर्घं न भवति, तथापि अस्माभिः अस्य पठनं तु कर्तव्यमेव अस्ति। यथाक्रमं वयं गच्छन्तः स्मः। अस्तु, तत्र आदौ मूले कथयति रुधिर आवरणे, आवरणार्थे अयं धातुः भवति, एवं खलु, अवरोधविशेषः। तत्र कथयति नवस्वरितेतः इरितश्च, नाम इतः अनन्तरं स्वरितेतः धातवः नव वर्तन्ते, अर्थात् उभयपदिनः। स्वरितं यतः कर्तृविप्राये क्रियाफले इत्यनेन उभयपदित्वं भवति। अतः अपि च किम् उक्तवान्, इरितश्च, इरितः अपि एते वर्तन्ते। इर इति संज्ञा वाच्या इति च वयं जानीमः तस्य प्रयोजनम्। इरितो वा इत्यादीनि प्रयोजनानि भवन्ति, तानि यथास्थानं स्मरिष्यन्ते, तानि उपयुज्य यथा योग्यं रूपाणि साधयिष्यन्ते एव। सम्यक् भवतु। इदानीम् अग्रे धातुः नाम यः धातुः पठितुम् आरब्धाः तत्र, अपि च अग्रे ये पठिष्यन्ते धातवः, तेषु च धातुषु का व्यवस्था वर्तते विकरणस्य, तदर्थं सूत्रमुच्यते। रुधादिभ्यश्नम् इत्यस्ति। रुधादिभ्यः इति पञ्चमी विभक्तेः एकवचनान्तं भवति, नैव बहुवचनान्तं भवति। रुध् आदौ येषां ते रुधादयः, तेभ्यः रुधादिभ्यः श्नम् इति प्रथमान्तं भवति। तत्र प्रकृते तदेव कर्तृषप् इत्यादिषु यथा अस्माभिः अनुवृत्तयः चिन्तिताः, तद्वत् प्रकृतेपि, नाम सार्वधातुके यक् इत्यतः यक् इत्यनुवर्तते, किञ्च तत्र कर्तरि शप् इति खलु पठितं, ततः कर्तरि इति अनुवर्तते। अतः सूत्रार्थं कथयति
कर्तृर्थे सार्वधातुके परे रुधादिभ्यः श्नं प्रत्ययः स्यात् स्वार्थे इत्यर्थः। नाम धातोः यः अर्थः तस्मिन्नेव अर्थे अयमपि प्रत्ययो भवति, यस्य पृथक् अर्थः नास्ति इति भावः। तदाह शपोपवाद इति मूले उक्तं शपोपवादः नाम शपं प्रवाद्य इदं प्रवर्तते। नाम यद्यपि शपः कृते यानि निमित्तानि अपेक्षितानि भवन्ति तान्यपि अत्र वर्तन्ते एव, परन्तु प्रकृते अयम् अपवादः वर्तते शपः। कुतः? लक्ष्यानुरोधेन, लक्ष्याणि तथा अपेक्षितानि सन्ति अतः। सम्यक् कथयति व्याख्याता। श्नमि शमावितौ अपि च रुधिर आवरणे इति धातुना रुधादिभ्यश्नम् इति च सूत्रस्य आरम्भात् रुधादिप्रकरणस्यास्य प्रथमस्य पाठस्यापि आरम्भः जातः वर्तते इत्यपि अस्माभिः बुद्धौ स्थापनीयम्। अस्तु, कथयति श्नमि मिता शमामितौ नाम शकारः शमावितौ इति न शमावितौ नाम शकारः मकारश्च इत्संज्ञकः अत्र वर्तते इति भावः। तत्र अग्रे कथयति मित्वस्य फलमाः मित्वात् अन्त्यात् अचः पर इति। मितिजोऽन्त्यात् परः इति पठितं खलु, अतः इत्यस्ति। प्रत्ययत्वात् शकारस्येति संज्ञा नाशनम् इति प्रत्यय एव खलु, विकरणप्रत्ययः खलु, अतः शकारस्य इति संज्ञा भवति, तस्य लोपः भवति। अतः तत्र वस्तुतः मित् वर्तते, मित्वात् तदेव मितिजोऽन्त्यात् परः इति परिभाषा भवति, मित्वात् अन्त्यात् चः परः इति। कथयति शकारनिर्देशस्तु श्नसोरल्लोपः श्नान्नलोपः इति विशेषणार्थः। शित्वात् सर्वादेशः इति न, परन्तु मित्करणसामर्थ्यात् अयम् आगमः भवति। तर्हि शित्करणं कुतः? शित्करणं चेत् श्नसोरल्लोपः श्नान्नलोपः इत्यत्र प्रयोजनम् अथवा तानि कार्याणि अपि भवेयुः। तदर्थं प्रकृते शकारानुबन्धः पठितः वर्तते, अथवा शकारनिर्देशः सूत्रे कृतः दृश्यते इति भावः। कथयति न तु सार्वधातुकसंज्ञार्थः, नाम तिंशित् सार्वधातुकम् इत्यनेन तस्य सार्वधातुकसंज्ञा कर्तव्या, तदर्थमयं श्नं षित् विहितः इति न शङ्कनीयं। कुतः? फलाभावात्, प्रयोजनमेव नास्ति। एवं खलु कथयति न च सार्वधातुकमपि इति ङित्वे गुणनिषेधः फलमिति शङ्क्यम्। एवं खलु, तथा न शङ्कनीयं। कुतः? श्नमः पूर्वस्य इगन्तस्य अङ्गत्वाभावादेव गुणाभावप्रसक्तेः। श्नमः पूर्वस्य इगन्तस्य नाम यद् इगन्तं भवति तस्य अङ्गत्वाभावः, नाम अङ्गत्वं न भवति, अतः गुणोऽपि न भवति। यदि श्नमः पूर्वं क्वचित् इगन्तत्वं लभ्यमानमस्ति तर्हि अपि खलु तत्र अङ्गत्वाभावः, तस्य अङ्गत्वं नास्ति। गुणस्तु गुणाय तु अङ्गत्वं खलु अपेक्षितम्, इगन्तम् अङ्गमपेक्षितम्। एवं खलु, अङ्गञ्च किं? यस्मात् प्रत्ययः विधीयते तदङ्गं भवति। श्नमः पूर्वं यः इगन्तः भागः भवति, यथा रुद् इत्यत्र उकारः रु इति यः वर्तते भागः, तस्य इक अन्ते अस्ति उकारः, परन्तु इगन्तम् अङ्गं न तत्। एवं खलु, इगन्तम् अङ्गं नास्ति इति कृत्वा इगन्ताङ्गत्वात् तत्र गुणस्य प्रसक्तिरपि न भवति। गुणस्य प्रसक्तिरेव नास्ति तर्हि किमर्थं तस्य निषेधाय तत्र नाम सार्वधातुकमपि इति प्रयोजनम् अन्वेषणीयम्। एवं खलु, अतः तत्र श्नसोरल्लोपः श्नान्नलोपः इति विधिद्वयाय एव प्रकृते शकारानुबन्धः श्नमि कृतो वर्तते इति भावः। शकारानुबन्धः अथवा शकारनिर्देशो वा प्रकृते कृतः वर्तते इति भावः। एवं खलु, इति अत्र कश्चन भवति विशेषः। अग्रे किं कथयति व्याख्याता, कः पक्षः व्याख्यात्रा उपस्थाप्यते, मूले च कः विषयः प्रचलति इति पठामः। कथयति
ननु श्नमः प्राक् परत्वाल्लघूपधगुणे कृते पश्चात् श्नमि रोणद्धि इति स्यात् इत्यत आह। प्रयोगः कः अपेक्षितः? रोणद्धि इति। अतः एवम् अनिष्टं रूपं प्रसक्तं स्यात् इत्यत आह। नित्यत्वात् गुणं बाधते इति मूले उक्तं खलु। नित्यत्वात् गुणं बाधते। कः? श्नं। कथयति? कृते अकृते च गुणे प्रवृत्तेः श्नं नित्यः। कृताकृतप्रसङ्गी यः विधिः सः नित्यः इति पूर्वं वयं पठितवन्तः स्मः खलु। नाम परिभाषाप्रकरणादारभ्यैव वयमिदं शृण्वन्तः स्मः। एवं खलु कथयति? तस्मिन् सति लघूपधत्वागुणाभावान् न गुणिति भावः। अतः रोणद्धि न भवति, ऋणद्धि इत्येव भवति। मूले ऋणद्धि इत्युक्तं खलु। तत्र व्याख्याता कथयति ऋणधति इति स्थिते झषस्तथोर्धोधः इति धत्वे नाम तकारस्य धकारः भवति। ऋणधधि णत्वमिति भावः। नाम तत्र पूर्वधकारस्य तु झलाञ्जर्झरि इत्यनेन दकारः भवति जष्ट्वेन। अतः ऋणद्धि इति रूपं तत्र प्रथमपुरुषस्य एकवचने सिद्धं भवति। द्विवचने कश्चन विशेषः उच्यते। कथयति? ऋणधतस् इति स्थिते प्रक्रियां दर्शयति। तत्र श्नसोरल्लोपः कथयति? ङिति सार्वधातुके तद्विधेरिति भावः। कः? श्नसोरल्लोपः नाम श्न इत्येतस्य अस् इत्येतस्य च अकारस्य लोपः भवति। अतः का स्थितिः जायते? ऋणधतस् इति स्थिते णस्य णत्वमाशङ्क्याः णत्वस्य असिद्धत्वात् अनुस्वारः। एवं खलु। एवं परसवर्णश्च भवति। कथयति? ननु कृते परसवर्णे तस्य नस्य णत्वम् अस्तु इत्यत आह। तस्य असिद्धत्वात् मूले तस्य असिद्धत्वान् णत्वं न। तस्य कस्य? परसवर्णसम्पन्नस्य इत्यर्थः। असिद्धत्वात् णत्वं न भवति इति खलु। अग्रे कथयति? ननु इह अल्लोपस्य अचः परस्मिन् स्थाने अचः परस्मिन् पूर्वविधौ इति स्थानिवत्वात् कथम् अनुस्वारपरसवर्णौ इत्यत आह न पदान्तेति। मूले उक्तं खलु। न पदान्तद्विर्वचनवरे लोपस्वरसवर्णानुस्वारदीर्घश्चरविधिषु इति सूत्रेण अनुस्वारपरसवर्णयोः अल्लोपो न स्थानिवत्। एवं खलु। रुन्धः इति प्रयोगः भवति। तत्र कथयति? झषस्ततोर्धोधः इति धः नाम तसः यः तकारः वर्तते तस्य तकारस्य धकारः भवति। रुन्धः इति कश्चन विशेषः भवति। इदानीं ऋणद्धि रुन्धः मध्यमपुरुषे रूपद्वयं नाम एकधकारयुक्तम् एकं रूपं द्विधकारयुक्तं च अपरं रूपम् अपि अत्र वयं साधयितुं शक्नुमः। एवं खलु। रुधतस् श्नं रुणधतस्। एवं खलु। श्नसोरलोपः इत्यनेन अकारस्य लोपः। रुणधतस् तस् झषस्तोर्धोधः इत्यनेन तकारस्य धकारः प्रथमधकारस्य झरोझरिसवर्णे इत्यनेन विकल्पेन लोपः भवति। एवं खलु। अतः रुन्धस् रुन्धः इति रूपं भवति। एवं खलु। यस्मिन् पक्षे लोपः न भवति तस्मिन् पक्षे प्रथमधकारस्य जष्टुं भवति। रुन्धः इति अपि रूपं भवति। अतः रूपद्वयमत्र वयम् अस्माभिः अवगन्तव्यं। द्विवचने रुन्धः रुन्धः इति। बहुवचने रुन्धन्ति इति अस्ति। तत्र व्याख्याता कथयति किमपि न कथयति तावदेव। नाम इङ्गितं करोति रूपं प्रति तावदेव। रुन्धन्ति झस्य अन्तादेशः भवति।
द्विवचने मध्यमपुरुषस्य एकवचने अथवा मध्यमपुरुषस्य सर्वाणि रूपाणि व्याख्याता कथयति। रुणत्सि, रुन्थः रुन्थ, तत्रापि रूपद्वयं मध्य द्विवचने रुन्थः रुन्थः इति क्रमशः एकधकारयुक्तं द्विधकारयुक्तं च रूपं। बहुवचने अपि रुन्ध रुन्ध इति रूपद्वयम्। उत्तमपुरुषस्य एकवचने व्याख्याता कथयति रुणध्मि। अपि च अयं द्विकर्मकः भवति धातुः अस्माभिः दुह्याच् पच दण्ड इत्यादि कारिकासु इत्यादि कारिकायां तत्र कारकेषु पठितम्। आम्, रुणध्मि रुणध्वः रुणध्मः इति उत्तमपुरुषे रूपाणि व्याख्यात्रा उक्तानि। आम्, तत्र स्वरितेतः अतः आत्मनेपदपक्षे अपि रूपाणि भवन्ति। रुन्धे इति लटि पदस्य आत्मनेपदपरतः एकं रूपं दत्तं। व्याख्याता पूरयति प्रथमपुरुषं रुन्धाते रुन्धते एवं खलु। मध्यमपुरुषस्य च रूपाणि कथयति रुन्त्से रुन्धाथे रुन्ध्वे। उत्तमपुरुषस्यापि कथयति रुन्धे रुन्ध्वहे रुन्ध्महे। सम्यक्। तत्र आम्, अग्रे मूले लुटः रूपं दृश्यते। नैव, परन्तु लटः अनन्तरं लिटः रूपाणि आदौ वक्तव्यानि खलु। अतः परस्मैपदे रुरोध रुरुधतुः रुरुधुः रुरोधिथ रुरुधतुः रुरुधत्थुः रुरुध रुरोध रुरुधिव रुरुधिम। लिटि रुरुधे रुरुधाते रुरुधिरे रुरुधिषे रुरुधाथे रुरुधिध्वे रुरुधे रुरुधिवहे रुरुधिमहे इति इमानि च रूपाणि लिटि भवन्ति। आम्, लुटि परस्मैपदे मूले रूपमेकं दत्तमस्ति रोद्धा। रोद्धा रोद्धारौ रोद्धारः रोद्धासि रोद्धास्थः रोद्धास्था रोद्धास्मि रोद्धास्वः रोद्धास्मः इति परस्मैपदपक्षे। रोद्धा रोद्धारौ रोद्धारः रोद्धासे रोद्धासाथे रोद्धाध्वे रोद्धाहे रोद्धास्वहे रोद्धास्महे इति आत्मनेपदपक्षे। ततः लृटि अग्रे रूपाणि भवन्ति परस्मैपदपक्षे। तत्र लृटि लृटि रोत्स्यति रोत्स्यत, यतो हि अनिट् खलु धातुः। रोत्स्यति रोत्स्यतः रोत्स्यन्ति रोत्स्यसि रोत्स्यथः रोत्स्यथ रोत्स्यामि रोत्स्यावः रोत्स्यामः। आत्मनेपदपक्षे रोत्स्यते रोत्स्येते रोत्स्यन्ते रोत्स्यसे रोत्स्येथे रोत्स्यध्वे रोत्स्ये रोत्स्यावहे रोत्स्यामहे। ततः मूले रोत्स्यति रोत्स्यते इति दत्तमस्ति। रुणद्धु रुन्धात् इति तत्र लोटः अपि रूपाणि दत्तानि सन्ति। रुन्धि रुणधानि। अस्तु, वदामः आदौ लोटि क्रमशः। तत्र रुणद्धु रुन्धात् रुन्धां रुन्धन्तु रुन्धि रुन्धात् रुन्धं रुन्ध रुणधानि रुणधाव रुणधाम इति इमानि च रूपाणि भवन्ति लोटि परस्मैपदे। आत्मनेपदस्य एकं रूपं मूले दत्तमस्ति रुणधै, अर्थात् उत्तमपुरुषस्य एकवचनस्य इदं रूपं भवति। अत्र रुन्धां रुन्धातां रुन्धतां रुन्त्स्व रुन्धाथां रुन्ध्वं रुणधै रुणधावहै रुणधामहै इति इमानि रूपाणि भवन्ति। अग्रे लङः एकं क्रियापदं मूले दृश्यते अरुणत् परस्मैपदपक्षे। द्विवचनस्यापि दृश्यते अरुन्धाम् अरुणत् अरुन्धाम् अरुन्धन् अरुणत् मध्यमपुरुषे रूपद्वयम्। अरुणत् अरुणः व्याख्याता कथयति लङि हल्ङ्यादिना तिपो लोपः धस्य चर्त्वविकल्पः। एवं खलु। अग्रे कथयति सिपितु हल्ङ्यादिना लुप्ते दश्च इति ऋत्वविकल्पं मत्वा आह अरुणत् अरुणः इति विशेषः। उत्तमपुरुषस्य एकवचने अरुणत् अरुणः। द्विवचने अरुन्धम् अरुन्ध अरुणधम् अरुन्ध्व अरुन्ध्मः इति च उत्तमपुरुषे
इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे आत्मनेपदपक्षे एकं रूपं मूले दत्तं दृश्यते। अरुद्धत् नैव एतत् लुङः चर्चा अस्ति। अस्तु, आत्मनेपदपक्षे रूपाणि वक्तव्यानि सन्ति। अरुन्ध अरुन्धाताम् अरुन्धता अरुन्धाः अरुन्धाताम् अरुन्धम् अरुन्धि अरुन्धुफैः अरुन्धमैः इति लङि आत्मनेपदे रूपाणि भवन्ति। समीचीनं। ततः अग्रे विधिलिङि परस्मैपदे व्याख्यात्र उच्यते रुन्ध्यात्। रुन्ध्यात् रुन्ध्यास्तां रुन्ध्यासुः रुन्ध्याः रुन्ध्यास्तं रुन्ध्यास्ता रुन्ध्यासं रुन्ध्यासु रुन्ध्यास्मा। नैव विधिलिङि या सुटः प्रसङ्गः नास्ति, नैव सुटः प्रसङ्गः नास्ति खलु। पुनः वदामि, रुन्ध्यात् रुन्ध्यातां रुन्ध्युः रुन्ध्याः रुन्ध्यातं रुन्ध्यात रुन्ध्यां रुन्ध्याव रुन्ध्याम। सम्यक्। आत्मनेपदपक्षे व्याख्यात्र उच्यते रूपमेकं रुन्धीता। विधिलिङि एव। रुन्धीता रुन्धीयातां रुन्धीरन् रुन्धीधाः रुन्धीयातां रुन्धीध्वं रुन्धीय रुन्धीवहि रुन्धीमहि इति विधिलिङि रूपाणि इमानि भवन्ति। आशीर्लिङि तत्र मूले न दत्तमस्ति, व्याख्यात्रापि चर्चा कृता दृश्यते, परन्तु तत्र आत्मनेपदपक्षे एव सः कथयन् अस्ति। रुन्ध्यात् रुन्धीत् इति तु सः विधिलिङः रूपद्वयम् उक्तवान्। आशीर्लिङि तावत् परस्मैपदपक्षे रुत्सीष्ट नैव रुद्ध्यात् रुद्ध्यास्तां रुद्ध्यासुः रुद्ध्याः रुद्ध्यास्तं रुद्ध्यास्ता रुद्ध्यासं रुद्ध्यास्व रुद्ध्यास्म। आत्मनेपदपक्षे रुत्सीष्ट रुत्सीयास्तां रुत्सीरन् रुत्सीष्ठाः रुत्सीयास्थां रुत्सीध्वं रुत्सीय रुत्सीवहि रुत्सीमहि। ततः लुङ्लकारः अग्रे भवति। लुङः अरुधत् अरौत्सीत् अरुद्धा इति त्रिविधं रूपं मूले प्रदत्तं दृश्यते। कथयति, इरित्वात्, इरितो वा इति सूत्रं पठितं खलु। इरित्वात् अङ्विकल्पं मत्वा आह अरुधत्। तर्हि अङः पक्षे अरुधत् अरुधताम् अरुधन् अरुधन् अरुधः अरुधतम् अरुधता अरुधम् अरुधाव अरुधाम। सम्यक्। ततः कथयति अरौत्सीत् इति मूले उक्तं खलु। व्याख्याता कथयति अङ्भावे सिचि हलन्तलक्षणा वृद्धिः। सम्यक्। अतः अरौत्सीत् अरौद्धाम् अरौत्सुः अरौत्सीः अरौद्धम् अरौद्धा अरौत्सम् अरौत्स्व अरौत्स्म इति इमानि रूपाणि भवन्ति। लुङस्तङ्याः अरुद्धा कथयति झलो झल् इति सिज्लोपः। अतः अरुद्ध अरुत्साताम् अरुत्सता अरुद्धाः अरुत्साताम् अरुध्वम् अरुत्सि अरुत्स्वहि अरुत्स्महि इति इमानि च रूपाणि भवन्ति। ततः लृङ्लकारः अग्रे भवति। तस्य परस्मैपदे अरोत्स्यत् अरोत्स्यताम् अरोत्स्यन् अरोत्स्यः अरोत्स्यतम् अरोत्स्यता अरोत्स्यम् अरोत्स्याव अरोत्स्याम इति इमानि रूपाणि भवन्ति। सम्यक्। आत्मनेपदपक्षे अरोत्स्यता अरोत्स्येताम् अरोत्स्यन्त अरोत्स्यताः अरोत्स्येताम् अरोत्स्यध्वम् अरोत्स्ये अरोत्स्यावहि अरोत्स्यामहि इति प्रथमस्य रुधिर इति धातोः रूपाणि भवन्ति। अधुना तावत् अग्रिमः धातुः अस्माभिः पठ्यते। सः धातुः भवति भिदिरविदारणे। विदारणार्थकः अयं धातुः भवति। लटि भिनत्ति भिन्ते इति रूपद्वयं मूले दृश्यते। वयं सर्वाणि रूपाणि कथयामः। भिनत्ति भिन्तः भिन्दन्ति भिनत्सि भिन्थः भिन्थ भिन्दामि भिन्दावः नैव भिनद्मि भिन्द्वः भिन्द्मः। व्याख्याता कथयति
भिन्तः भिन्दन्ति भिनत्सि भिन्तः भिन्थः भिनद्मि भिनद्वः भिनद्मः। अस्तु, आत्मनेपदपक्षे अपि व्याख्याता कथयति भिन्ते, भिन्दाते भिन्दते भिन्से भिन्दाथे भिन्ध्वे भिन्ते भिन्ध्वहे भिन्द्महे। लीटि कानिचन रूपाणि व्याख्याता कथयन्नस्ति बिभेद बिभेदिथ बिभीतिव बिभिते बिभिदिषे। वयं क्रमशः इमानि रूपाणि वदामः। आदौ परस्मैपदपक्षे बिभेद बिभिदतुः बिभिदुः बिभेदिथ बिभिदथुः बिभिदा बिभेद बिभिदिव बिभिदिम। लिटि विविधे विविधाते विविधिरे विविधिषे विविधाथे बिभिदिध्वे बिभिदे बिभिधिवहे बिभिदिमहे। लुटि परस्मैपदे भेत्ता भेत्तारौ भेत्तारः भेत्तासि भेत्तास्थः भेत्तास्थः भेत्तास्मि भेत्तास्वः भेत्तास्मः। आत्मनेपदपक्षे भेत्ता भेत्तारौ भेत्तारः भेत्तासे भेत्तासाथे भेत्ताध्वे भेत्ताहे भेत्तास्वहे भेत्तास्महे। मूले तु एकमेव रूपं दत्तमस्ति अविशेषात् भेत्ता। लृटः अपि एकं रूपं मूले दृश्यते भेत्स्यति। भेत्स्यति भेत्स्यतः भेत्स्यन्ति भेत्स्यसि भेत्स्यथः भेत्स्यथ भेत्स्यामि भेत्स्यावः भेत्स्यामः। लृटि भेत्स्यते भेत्स्येते भेत्स्यन्ते भेत्स्यसे भेत्स्येथे भेत्स्यध्वे भेत्स्ये भेत्स्यावहे भेत्स्यामहे। लोटि भिनत्तु भिन्तात् भिन्तां भिन्दन्तु भिन्ति भिन्धि भिन्तात् भिन्तं भिन्त भिनदानि भिनदाव भिनदाम। लोटि आत्मनेपदे भिन्तां भिन्दातां भिन्दतां भिन्स्व भिन्दाथां भिन्द्वं भिनदै भिनदावहै भिनदामहै इति इमानि रूपाणि भवन्ति। अग्रे लङ्लकारः भवति। मूले अभिनत् अभिनः अभिनदम् अभिन्ता इति इमानि रूपाणि लङि प्रदत्तानि वर्तन्ते कथयति। प्रथमपुरुषे कथं रूपाणि अभिनत् नाम परस्मैपदपक्षे अभिनत् अभिन्ताम् अभिन्दन्। मध्यमपुरुषरूपद्वयम् अभिनत् अभिनः। तत्र अभिनः इत्यत्र कथयति दश्च इति रुर्वेति भावः। अतः कथम् अभिनः अभिनत् अभिनः अभिन्तम् अभिन्ता अभिनदम् अभिन्द्व अभिन्द्व अभिन्द्म। आत्मनेपदपक्षे कथयति तत्र अभिन्ता व्याख्याता कथयति लङि तङि रूपम्। नाम आत्मनेपदपक्षे लङि रूपमिति भावः। कथम् अभिन्ता अभिन्दाताम् अभिन्दता अभिन्दथाः अभिन्दाथ अभिन्दाथाम् अभिन्ध्वन् अभिन्दि अभिन्द्वहि अभिन्द्महि। सम्यक्। ततः अग्रे कथयति लुङः परस्मैपदे आह अभिदत् अभैत्सीत् कथयति इरित्वाद् अङ् वा इति भावः। सम्यक्। तर्हि परन्तु ततः पूर्वं विधिलिङ्गकारः आशीर्लिङ्गकारश्च भवति खलु। तस्यापि रूपाणि वदामः। विधिलिङ्गि परस्मैपदे भिन्द्यात् भिन्द्यातां भिन्द्युः भिन्द्याः भिन्द्यातं भिन्द्याता भिन्द्यां भिन्द्याव भिन्द्याम। विधिलिङ्गि नाम आत्मनेपदपक्षे भिन्दीत भिन्दीयातां भिन्दीरन् भिन्दीथाः भिन्दीयाथां भिन्दीध्वं भिन्दीय भिन्दीवहि भिन्दीमहि। परस्मैपदे भित्यात् भित्यास्तां भित्यासुः भित्याः भित्यास्तं भित्यास्त भित्यासं भित्यास्व भित्यास्म। आशीर्लिङ्गि आत्मनेपदपक्षे नैव परस्मैपदपक्षे भित्यात् भित्यास्तां भित्यासुः भित्याः भित्यास्तं भित्यास्त भित्यासं भित्यासु भित्यास्म। आत्मनेपदपक्षे भित्सीष्ट भित्सीयास्तां भित्सीरन् भित्सीष्ठाः भित्सीयास्थां भित्सीध्वं भित्सीय भित्सीवहि भित्सीमहि। ततः परस्मैपदपक्षे लुङि तदेव लुङि तङ् तत्र लुङि रूपद्वयं दत्तमस्ति खलु मूले
रूपत्रयं दत्तमस्ति परस्मैपदपक्षे रूपद्वयं नाम इरितो वा इति विकल्पेन अङ् भवति। अङः पक्षे अभिदत् अभिदताम् अभिदन् अभिदः अभिदः अभिदताम् अभिदत अभिदम् अभिदाव अभिदाम। अङभावपक्षे नाम सिच नाम अङ् यस्मिन् पक्षे न भवति स्यः पक्षे अभैत्सीत् अभैत्ताम् अभैत्सुः अभैत्सीः अभैत्तम् अभैत्त अभैत्सम् अभैत्स्व अभैत्स्म इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे व्याख्याता कथयति लुङितङ्याः अभित्ता इति मूले उक्तमस्ति खलु। अभित्ता एकं रूपं मूले प्रदत्तमस्ति। तत्र व्याख्याता कथयति झलो झलि इति सिज्लोपः अभित्साताम् इत्यादि। अस्तु, अभित्ता अभित्साताम् अभित्सता अभित्थाः अभित्साताम् अभित्वम् अभित्सि अभित्स्वहि अभित्स्महि। सम्यक्। लृङ्लकारे रूपाणि भवन्ति परस्मैपदे अभेत्स्यत् अभेत्स्यताम् अभेत्स्यन् अभेत्स्यः अभेत्स्यतम् अभेत्स्यत अभेत्स्यम् अभेत्स्याव अभेत्स्याम। आत्मनेपदपक्षे अभेत्स्यत अभेत्स्येताम् अभेत्स्यन्त अभेत्स्यथाः अभेत्स्येथाम् अभेत्स्यध्वम् अभेत्स्ये अभेत्स्यावहि अभेत्स्यामहि इति इमानि रूपाणि अत्र भवन्ति। इरित् अग्रिमः इतोपि अस्ति धातुः छिदिरद्वैधीकरणे इत्यस्ति। अयमपि धातुः तत्र सकर्मकः भवति, उभयपदी च। लुङः एव रूपद्वयं मूले उक्तं वर्तते। अच्छिदत् अच्छेत्सीत् अन्यानि रूपाणि वयं तत्र कथयामः। लटिपरस्मैपदे छिनत्ति छिन् छिनत्ति छिन्तः छिन्दन्ति छिनत्सि छिन्थः छिन्थ छिनद्मि छिनद्मि छिन्द्वः छिन्द्मः। आत्मनेपदे छिन्ते छिन्दाते छिन्दते छिन्त्से छिन्दः छिन्दाथे छिन्ध्वे छिन्दे छिन्द्वहे छिन्द्महे। लिटिपरस्मैपदे चिच्छेद चिच्छिदतुः चिच्छिदुः चिच्छेदिथ चिच्छिदथुः चिच्छिद चिच्छेद चिच्छिदिव चिच्छिदिम। लिटि आत्मनेपदे चिच्छिदे चिच्छिदाते चिच्छिदिरे चिच्छिदिषे चिच्छिदः चिच्छिदाथे चिच्छिदित्वे चिच्छिदे चिच्छिदिवहे चिच्छिदिमहे। लुटि परस्मैपदे छेत्ता छेत्तारौ छेत्तारः छेत्तासि छेत्तास्थः छेत्तास्थ छेत्तास्मि छेत्तास्वः छेत्तास्मः। आत्मनेपदे छेत्ता छेत्तारौ छेत्तारः छेत्तासे छेत्तासाथे छेत्ताध्वे छेत्ताहे छेत्तास्वहे छेत्तास्महे। लृटि परस्मैपदे छेत्स्यति छेत्स्यतः छेत्स्यन्ति छेत्स्यसि छेत्स्यथः छेत्स्यथ छेत्स्यामि छेत्स्यावः छेत्स्यामः। आत्मनेपदे छेत्स्यते छेत्स्येते छेत्स्यन्ते छेत्स्यसे छेत्स्येथे छेत्स्यध्वे छेत्स्ये छेत्स्यावहे छेत्स्यामहे। लोटि परस्मैपदे छिन्नत्तु छिन्तात् छिन्तां छिन्दन्तु छिन्धि छिन्तात् छिन्तं छिन्त छिनदानि छिनदाव छिनदाम। आत्मनेपदे छिन्तां छिन्दातां छिन्दतां छिन्त्स्व छिन्दातां छिन्ध्वं छिनदै छिनदावहै छिनदामहै। लङि परस्मैपदे अच्छिनत् अच्छिनताम् अच्छिनत् अच्छिन्ताम् अच्छिन्दन्। रूपद्वयं मध्यमपुरुषे दश्च इति विकल्पेन रुत्वं स्मर्तव्यम्। अच्छिनत् अच्छिनः अच्छिन्तम् अच्छिन्त उत्तमपुरुषे अच्छिनद् अच्छिन्द्व अच्छिन्द्म अच्छिन्म। तदनन्तरम् आत्मनेपदपक्षे अच्छिन्त अच्छिन्दाताम् अच्छिन्दत अच्छिन्थाः अच्छिन्दाताम् अच्छिन्ध्वम् अच्छिन्दि अच्छिन्द्वहि अच्छिन्दमहि। ततः विधिलिङि परस्मैपदे छिन्द्यात् छिन्द्यास्तां छिन्द्यासुः नैव छिन्द्युः छिन्द्यात् छिन्द्यातां छिन्द्युः छिन्द्याः छिन्द्यातं छिन्द्यात छिन्द्यां छिन्द्याव छिन्द्याम। विधिलिङि छिन्दीत छिन्दीयातां छिन्दीरन् छिन्दीथाः छिन्दीयातां छिन्दीध्वं छिन्दीय छिन्दीवहि छिन्दीमहि।
आशीलिङ्गि परस्मैपदे छिन्द्यात् छिन्द्यात् नैव छिद्यात् छिद्यास्तान् छिद्यासुः छिद्याः छिद्यास्तन् छिद्यास्त छिद्यासं छिद्यास्व छिद्यास्म आत्मनेपदे चित्सीष्ट चित्सीयास्तां चित्सीरन् चित्सीष्ठाः चित्सीयास्थां चित्सीत्वं चित्सीय चित्सीवहि चित्सीमहि तत्र ईरितो वा इति अङः विकल्पं मनसि कृत्य रूपद्वयं मूले दत्तमस्ति। अङः पक्षे अच्छिदत् अच्छिदताम् अच्छिदन् अच्छिदः अच्छिदतम् अच्छिदत अच्छिदम् अच्छिदाव अच्छिदाम अङभावपक्षे अच्छैत्सीत् अच्छैत्ताम् अच्छैत्सुः अच्छैत्सीः अच्छैत्तम् अच्छैत्त अच्छैत्सम् अच्छैत्स्व अच्छैत्स्म आत्मनेपदपक्षे अच्छित अच्छित्सा अच्छित्साताम् अच्छित्सत अच्छित्साः अच्छित्साथाम् अच्छित्थुम् अच्छित्सि अच्छित्स्वहि अच्छित्स्महि इति इमानि रूपाणि भवन्ति। लृङि परस्मैपदे अच्छेत्स्यत् अच्छेत्स्यताम् अच्छेत्स्यन् अच्छेत्स्यः अच्छेत्स्यताम् अच्छेत्स्यत अच्छेत्स्यम् अच्छेत्स्याव अच्छेत्स्याम लृङि आत्मनेपदपक्षे अच्छेत्स्यत अच्छेत्स्येताम् अच्छेत्स्यन्त अच्छेत्स्यथाः अच्छेत्स्येथाम् अच्छेत्स्यत्वम् अच्छेत्स्ये अच्छेत्स्ये अच्छेत्स्यावहि अच्छेत्स्यामहि इति इमानि रूपाणि एतद्धातोः भवन्ति। सम्यक् अग्रे पश्यामः किं कथयति ग्रन्थकारः। या मूले पुनः इरित् एकः धातुः अस्ति ऋचिरविरेचने इति। विरेचनं नाम मलशुद्धिः वा अथवा गर्भपातौ वा पृथक्करणं वा एतादृशेषु अर्थेषु प्रयुज्यते विरेचनशब्दः अथवा अयं धातुः। ऋचिरविरेचने ऋणक्तिरिङ्क्ते इति रूपद्वयं लटः प्रदत्तं वर्तते। तत्र परस्मैपदपक्षे सर्वाणि रूपाणि कथयामः। ऋणक्ति ऋङ्क्तः ऋञ्जन्ति ऋणक्ति ऋङ्क्तः बहुवचने मूलधातुः रिच् अस्ति खलु रिञ्चन्ति एवं ऋणक्ति ऋङ्क्तः रिञ्चन्ति मध्यमपुरुषे ऋणक्षि ऋङ्क्थः ऋङ्क्थ उत्तमपुरुषे ऋणच्मि ऋञ्च्वः ऋञ्च्मः एवम् आत्मनेपदे ऋङ्क्ते ऋञ्चाते ऋञ्चते ऋङ्क्षे ऋङ्क्षे ऋञ्चाथे ऋङ्ग्ध्वे ऋञ्चे ऋञ्च्वहे ऋञ्च्महे इति लटि रूपाणि भवन्ति। लिटः रूपद्वयं मूले दत्तमस्ति रिरेच इति परस्मैपदपक्षे रिरिचे इति आत्मनेपदपक्षे सर्वाणि रूपाणि वदामः। लटि लिटि परस्मैपदे रिरेच रिरिचतुः रिरिचुः रिरेचिथ रिरिचथुः रिरिच रिरेच रिरिचिव रिरिचिम एवं खलु। आत्मनेपदपक्षे रिरिचे रिरिचाते रिरिचिरे रिरिचिषे रिरिचाथे रिरिचिध्वे रिरिचे रिरिचिवहे रिरिचिमहे परस्मैपदपक्षे नैव लिटि सम्पन्नानि लुटि अग्रे मूले रेक्ता इति एकं रूपं दत्तमस्ति। परस्मैपदे आदौ वदामः रेक्ता रेक्तारौ रेक्तारः रेक्तासि रेक्तास्थः रेक्तास्था रेक्तास्मि रेक्तास्वः रेक्तास्मः आत्मनेपदपक्षे रेक्ता रेक्तारौ रेक्तारः रेक्तासे रेक्तासाथे रेक्ताद्वे रेक्ताहे रेक्तास्वहे रेक्तास्महे ततः लृट् लृटि परस्मैपदे रेक्षति रेक्षतः रेक्षन्ति रेक्षसि रेक्षथः रेक्षथा रेक्ष्यामि रेक्ष्यावः रेक्ष्यामः आत्मनेपदे रेक्षते रेक्षेते रेक्ष्यन्ते रेक्षसे रेक्षेथे रेक्षध्वे रेक्ष्ये रेक्ष्यावहे रेक्ष्यामहे ततः लोट् लकारस्य परस्मैपदपक्षे ऋणक्तु ऋङ्क्तात् ऋङ्क्तां ऋञ्चन्तु ऋङ्धि ऋङ्क्तात् ऋङ्क्तं ऋङ्क्त ऋणचानि ऋणचाव ऋणचाम सम्यक्
लोटि आत्मनेपदे रिङ्तां रिञ्चातां रिञ्चतां रिङ्क्ष्व रिञ्चाथां रिङ्ग्धुं ऋणचै ऋणचावहै ऋणचामहै। सम्यक्। लङि परस्मैपदे एकं रूपं मूलदत्तमस्ति अरिणक्। अरिणक् अरिङ्ताम् अरिञ्चन्। मध्यमपुरुषे अपि अरिणक् अरिङ्तम् अरिङ्त। उत्तमपुरुषे अरिणचम् अरिञ्च्व अरिञ्च्म। आत्मनेपदपक्षे अरिङ्त अरिञ्चाताम् अरिञ्चत अरिङ्क्थाः अरिञ्चाथाम् अरिङ्ग्धुम् अरिञ्चि अरिञ्च्वहि अरिञ्च्महि इति इमानि रूपाणि भवन्ति। ततः विधिलिङ्लकारे परस्मैपदे रिञ्चात् रिञ्चास्तां रिञ्चासुः रिञ्चाः रिञ्चास्तं रिञ्चास्त रिञ्चासं नैव पुनः वदामि रिञ्चात् रिञ्चातां रिञ्च्युः रिञ्चाः रिञ्चातं रिञ्चात रिञ्चां रिञ्चाव रिञ्चाम। विधिलिङ्गि आत्मनेपदे रिञ्चीत रिञ्चीयातां रिञ्चीरन् रिञ्चीथाः रिञ्चीयाथां रिञ्चीध्वं रिञ्चीय रिञ्चीवहि रिञ्चीमहि इति इमानि रूपाणि भवन्ति। ततः आशीर्लिङ्गि परस्मैपदे रिच्यात् रिच्यास्तां रिच्यासुः रिच्याः रिच्यास्तं रिच्यास्त रिच्यासं रिच्यास्व रिच्यास्म। आत्मनेपदे ऋक्षीष्ट ऋक्षीयास्तां ऋक्षीरन् ऋक्षीष्ठाः ऋक्षीयास्थां ऋक्षीध्वं ऋक्षीय ऋक्षीवहि ऋक्षीमहि। लुङि परस्मैपदे इरितो वा इति पुरस्कृत्य अङः पक्षे मूले अरिचत् इति रूपं दत्तम्। अरिचत् अरिचताम् अरिचन् अरिचः अरिचतम् अरिचत अरिचम् अरिचाव अरिचाम। अङभावपक्षे अरैक्षीत् इति मूलरूपं दत्तम्। अरैक्षीत् अरैक्ताम् अरैक्षुः अरैक्षीः अरैक्तम् अरैक्त अरैक्षम् अरैक्ष्व अरैक्ष्म। आत्मनेपदपक्षे अरिक्ता इति रूपं दत्तमस्ति मूले। अरिक्ता अरिक्षाताम् अरिक्षता अरिक्थाः अरिक्षाथाम् अरिग्ध्वम् अरिक्षि अरिक्ष्वहि अरिक्ष्महि। लृङि परस्मैपदे तत्र अरेक्षत् अरेक्ष्यताम् अरेक्ष्यन् अरेक्षः अरेक्ष्यतम् अरेक्षत अरेक्ष्यम् अरेक्ष्याव अरेक्ष्याम इति रूपाणि भवन्ति। आत्मनेपदपक्षे अरेक्षत अरेक्ष्येताम् अरेक्ष्यन्त अरेक्षथाः अरेक्ष्येताम् अरेक्ष्यध्वम् अरेक्ष्ये अरेक्ष्यावहि अरेक्ष्यामहि इति इमानि च रूपाणि भवन्ति। अग्रे धातुः वर्तते विचिरपृथग्भावे पृथग्भावार्थे अयं धातुः भवति। अस्तु। तत्र सकर्मकः एव अयं भावः अयं धातुः। लटः एकमेकं क्रियापदं मूले प्रदत्तं दृश्यते। विनक्ति विङ्क्ते तावदेव। परस्मैपदे आदौ रूपाणि कथयामः। विनक्ति विङ्क्तः विञ्चन्ति विनक्षि विङ्क्तः विङ्क्थ विनच्मि विनच्वः विनच्मः। सम्यक्। आत्मनेपदपक्षे विङ्क्ते विञ्चाते विञ्चते विङ्क्षे विञ्चाथे विङ्ग्ध्वे विञ्चे विञ्च्वहे विञ्च्महे। लिटि परस्मैपदे विवेच विविचतुः विविचुः विवेचिथ विविचत्थुः विविच विवेच विविचिव विविचिम। आत्मनेपदपक्षे विविचे विविचाते विविचिरे विविचिषे विविचाथे विविचिध्वे विविचे विविचिवहि विविचिमहे। लुटि परस्मैपदपक्षे वेक्ता वेक्तारौ वेक्तारः वेक्तासि वेक्तास्थः वेक्तास्थ वेक्तास्मि वेक्तास्वः वेक्तास्मः। लुटि आत्मनेपदपक्षे वेक्ता वेक्तारौ वेक्तारः वेक्तासे वेक्तासाथे वेक्ताध्ये वेक्ताहे वेक्तास्वहे वेक्तास्महे। परस्मैपदे लृटि वेक्षति वेक्षतः वेक्षन्ति वेक्षसि वेक्षथः वेक्षथ वेक्ष्यामि वेक्ष्यावः वेक्ष्यामः
आत्मनेपदे वेक्षते वेक्ष्यते वेक्ष्यन्ते वेक्षसे वेक्ष्यते वेक्षध्वे वेक्षे वेक्ष्यावहे वेक्ष्यामहे। लोटि परस्मैपदे विङ्क्तात् विनक्तु विङ्क्तात् विङ्क्तां विञ्चन्तु विङ्ग्धि विङ्क्तात् विङ्क्तं विङ्क्त विचना विनचानि विनचाव विनचाम। लोटि आत्मनेपदे विङ्क्तां विञ्चातां विञ्चतां विङ्क्ष्व विञ्चाथां विङ्ग्ध्वं विनचै विनचावहि विनचामहि। लङि परस्मैपदे अविनक् अविङ्क्ताम् अविञ्चन् अविनक् अविङ्क्तम् अविङ्क्त अविनचम् अविञ्च्व अविञ्च्म। आत्मनेपदपक्षे अविङ्क्त अविञ्चाताम् अविञ्चत अविङ्क्ताः अविञ्चाथाम् अविङ्ग्ध्वम् अविञ्चि अविञ्च्वहि अविञ्च्महि। विधिलिङि परस्मैपदपक्षे विञ्चात् विञ्चास्तां विञ्च्युः विञ्चात् विञ्चातां विञ्च्युः विञ्चाः विञ्चातं विञ्चात विञ्चां विञ्चाव विञ्चाम। आत्मनेपदे विञ्चीत विञ्चीयातां विञ्चीरन् विञ्चीथाः विञ्चीयाथां विञ्चीध्वं विञ्चीय विञ्चीवहि विञ्चीमहि। आशीलिङि परस्मैपदपक्षे विच्चात् विच्चास्तां विच्चासुः विच्चाः विच्चास्तं विच्चास्त विच्चासं विच्चास्व विच्चास्म। आत्मनेपदे विक्षीष्ट विक्षीयास्तां विक्षीरन् विक्षीष्टाः विक्षीयास्थां विक्षीध्वं विक्षीय विक्षीवहि विक्षीमहि। लुङि परस्मैपदपक्षे अङः पक्षे अविचत् अविचताम् अविचन् अविचः अविचतम् अविचत अविचम् अविचाव अविचाम। अङभावपक्षे अवैक्षीत अवैक्ताम् अवैक्षुः अवैक्षीः अवैक्तम् अवैक्त अवैक्षम् अवैक्ष्व अवैक्ष्म। ततः आत्मनेपदपक्षे लुङि अविक्त अविक्षाताम् अविक्षत अविक्ताः अविक्षाताम् अविग्ध्वम् अविक्षि अविक्ष्वहि अविक्ष्महि। लृङि परस्मैपदे अवेक्ष्यत् अवेक्षताम् अवेक्ष्यम् अवेक्ष्यः अवेक्षतम् अवेक्षत अवेक्ष्यम् अवेक्ष्याव अवेक्ष्याम। आत्मनेपदपक्षे अवेक्षत अवेक्ष्येताम् अवेक्ष्यन्त अवेक्षथाः अवेक्ष्येथाम् अवेक्ष्यध्वम् अवेक्ष्ये अवेक्ष्यावहि अवेक्ष्यामहि इति अस्य विचिरि इति धातोः रूपाणि भवन्ति। तत्र अग्रिमः धातुः भवति क्षुदिरा इति नैव क्षुदिर् इति। तत्र सम्पेषणे क्षुदिरसम्पेषण सम्पेषणार्थकः अयं भवति धातुः। समीचीनतया पेषणं सम्पेषणम् इति वा तस्मिन्नेव अर्थे भवति। अस्तु, तत्र क्षुणक्ति क्षुन्ते इति लटः रूपद्वयं मूले प्रदत्तं वर्तते। अस्तु, लटि वदामः। क्षुणत्ति क्षुन्तः क्षुन्दन्ति एवं खलु। ततः वस्तुतः मूले क्षुणक्ति इति दृश्यते, तथा न स्यात् खलु, क्षुणत्ति इति स्यात्। क्षुणक्ति इति तु न युज्यते। अस्तु, यतो धातुः वर्तते क्षुद् इति, क्षुणत्ति एवमेव दकारस्य चर्त्वं भविष्यति। अस्तु, क्षुणत्ति क्षुन्तः क्षुन्दन्ति क्षुणत्सि क्षुन्थः क्षुन्थ क्षुणद्मि क्षुणद्वः क्षुन्द्वः क्षुन्द्मः। आत्मनेपदे क्षुन्ते क्षुन्दाते क्षुन्दते क्षुन्त्से क्षुन्दाथे क्षुन्ध्वे क्षुन्दे क्षुन्द्वहे क्षुन्द्महे। लिटि परस्मैपदे चुक्षोद चुक्षुदतुः चुक्षुदुः चुक्षोदिथ चुक्षुदथुः चुक्षुद चुक्षोद चुक्षुदिव चुक्षुदिम। आत्मनेपदपक्षे चुक्षुदे चुक्षुदाते चुक्षुदिरे चुक्षुदिशे चुक्षुदाथे चुक्षुदित्वे चुक्षुदे चुक्षुदिवहे चुक्षुदिमहे। लुटि परस्मैपदे क्षोत्ता क्षोत्तारौ क्षोत्तारः क्षोत्तासि क्षोत्तास्थः क्षोत्तास्था क्षोत्तास्मि क्षोत्तास्वः क्षोत्तास्मः। आत्मनेपदे क्षोत्ता क्षोत्तारौ क्षोत्तारः क्षोत्तासे क्षोत्तासाथे क्षोत्ताध्वे क्षोत्ताहे क्षोत्तास्वहे क्षोत्तास्महे। लृटि परस्मैपदे
क्षोत्स्यति क्षोत्स्यतः क्षोत्स्यन्ति क्षोत्स्यसि क्षोत्स्यथः क्षोत्स्यथः क्षोत्स्यामि क्षोत्स्यावः क्षोत्स्यामः। आत्मनेपदे क्षोत्स्यते क्षोत्स्येते क्षोत्स्यन्ते क्षोत्स्यसे क्षोत्स्येथे क्षोत्स्यद्वे क्षोत्स्ये क्षोत्स्यावहे क्षोत्स्यामहे। लोटि परस्मैपदे क्षुणत्तु क्षुन्तात् क्षुन्तां क्षुन्दन्तु क्षुन्धि क्षुन्तात् क्षुन्तं क्षुन्ता क्षुणदानि क्षुणदाव क्षुणदाम। आत्मनेपदे क्षुन्तां क्षुन्दातां क्षुन्दतां क्षुन्स्व क्षुन्दातां क्षुन्ध्वं क्षुणदै क्षुणदावहै क्षुणदामहै। लङि परस्मैपदे अक्षुणत् अक्षुन्ताम् अक्षुन्दन् अक्षुणः अक्षुणत् अक्षुणः दश्च इति स्मर्तव्यम्। अक्षुन्तम् अक्षुन्ता अक्षुणदम् अक्षुणदम् अक्षुन्द्व अक्षुण्म। एवं खलु अक्षुदत् अक्षौत्सीत् अक्षुत्त इति मूले तु लुङः रूपाणि दत्तं सन्ति। अस्तु, लङि आत्मनेपदे कथयामः। अक्षुन्ता अक्षुन्दाताम् अक्षुन्दता अक्षुन्थाः अक्षुन्दाथाम् अक्षुन्ध्वम् अक्षुन्दि अक्षुन्द्वहि अक्षुन्द्महि। ततः विधिलिङि परस्मैपदे क्षुन्द्यात् क्षुन्द्यातां क्षुन्द्युः क्षुन्द्याः क्षुन्द्यातं क्षुन्द्यात क्षुन्द्यां क्षुन्द्याव क्षुन्द्याम। विधिलिङि आत्मनेपदे क्षुन्दीत क्षुन्दीयातां क्षुन्दीरन् क्षुन्दीथाः क्षुन्दीयाथां क्षुन्दीध्वम् क्षुन्दीय क्षुन्दीवहि क्षुन्दीमहि। आशीलिङि परस्मैपदे क्षुद्यात् क्षुद्यास्तां क्षुद्यासुः क्षुद्याः क्षुद्यास्तं क्षुद्यास्त क्षुद्यासं क्षुद्यास्व क्षुद्यास्म। ततः आत्मनेपदे आशीलिङि क्षुत्सीष्ट क्षुत्सीयास्तां क्षुत्सीरन् क्षुत्सीष्ठाः क्षुत्सीयास्थां क्षुत्सीध्वम् क्षुत्सीय क्षुत्सीवहि क्षुत्सीमहि। सम्यक्। ततः लुङि परस्मैपदे तदेव इरितो वा इत्यनेन अङः पक्षे परस्मैपदे अक्षुदत् अक्षुदताम् अक्षुदन् अक्षुदः अक्षुदतम् अक्षुदत अक्षुदम् अक्षुदाव अक्षुदाम। अङभावपक्षे नाम सिचः पक्षे अक्षौत्सीत् अक्षौत्ताम् अक्षौत्सुः अक्षौत्सीः अक्षौत्तम् अक्षौत्त अक्षौत्सम् अक्षौत्स्व अक्षौत्स्म। लृङि आत्मनेपदे नैव लुङि एव आत्मनेपदे अक्षुत्ता अक्षुत्सातां मूले दत्तमस्ति खलु अक्षुत्ता अक्षुत्ता अक्षुत्साताम् अक्षुत्सत अक्षुत्थाः अक्षुत्साताम् अक्षुध्वम् अक्षुत्सि अक्षुत्स्वहि अक्षुत्स्महि। ततः लृङि परस्मैपदे अक्षोत्स्यत् अक्षोत्स्यताम् अक्षोत्स्यन् अक्षोत्स्यः अक्षोत्स्यतम् अक्षोत्स्यत अक्षोत्स्यम् अक्षोत्स्याव अक्षोत्स्याम। ततः लृङि आत्मनेपदे अक्षोत्स्यत अक्षोत्स्येताम् अक्षोत्स्यन्त अक्षोत्स्यथाः अक्षोत्स्येथाम् अक्षोत्स्यध्वम् अक्षोत्स्ये अक्षोत्स्यावहि अक्षोत्स्यामहि इति इमानि रूपाणि तत्र भवन्ति। अग्रे धातुः भवति युजिरयोगे इति। तस्य लुटः एकमेव रूपं दत्तमस्ति योक्ता नाम अनिट् अस्ति अयमिति ध्वनयितुम्। अस्तु, लटि परस्मैपदे युनक्ति युङ्क्तः युञ्जन्ति युनक्षि युङ्क्थः युङ्क्थ युनज्मि युनज्वः युनज्मः। लटि आत्मनेपदे एव लटि एव आत्मनेपदे युङ्क्ते युञ्जाते युञ्जते युङ्क्षे युञ्जाथे युङ्ध्वे युञ्जे युञ्ज्वहे युञ्ज्महे। ततः परस्मैपदे लिटि युयोज युयुजतुः युयुजुः युयोजिथ युयुजथुः युयुज युयोज युयुजिव युयुजिम।
आत्मनेपदे युयुजे युयुजाते युयुजिरे युयुजिषे युयुजाते युयुजिध्वे युयुजे युयुजिवहे युयुजिमहे। लुटि परस्मैपदे योक्ता योक्तारौ योक्तारः योक्तासि योक्तास्थः योक्तास्था योक्तास्मि योक्तास्वः योक्तास्मः। आत्मनेपदे योक्ता योक्तारौ योक्तारः योक्तासे योक्तासाथे योक्ताध्वे योक्ताहे योक्तास्वहे योक्तास्महे। ततः लृटि परस्मैपदे योक्ष्यति योक्ष्यतः योक्ष्यन्ति योक्ष्यसि योक्ष्यथः योक्ष्यथ योक्ष्यामि योक्ष्यावः योक्ष्यामः। आत्मनेपदे योक्ष्यते योक्ष्येते योक्ष्यन्ते योक्ष्यसे योक्ष्येथे योक्ष्यथे योक्ष्ये योक्ष्यावहे योक्ष्यामहे। लोटि परस्मैपदे युङ्क्तात् नैव युनक्तु युङ्क्तात् युङ्क्तां युञ्जन्तु युङ्क्धि युङ्क्तात् युङ्क्तं युङ्क्ता योजन योनजानि योनजाव योनजाम। आत्मनेपदे युङ्क्तां युञ्जातां युञ्जतां युङ्क्ष्व युञ्जाथां युङ्क्ध्वं योनजै योनजावहै योनजामहै। लङि परस्मैपदे अनुयक् अयुनक् अयुङ्क्ताम् अयुञ्जन् अयुनक् अयुङ्क्तम् अयुङ्क्ता अयुनजम् अयुनजम् अयुञ्ज्व अयुञ्ज्म। ततः लङि आत्मनेपदे अयुङ्क्त अयुञ्जाताम् अयुञ्जत अयुङ्क्थाः अयुञ्जाताम् अयुङ्क्ध्वम् अयुञ्जि अयुञ्ज्वहि अयुञ्ज्महि। विधिलिङि परस्मैपदे युञ्जात् युञ्जातां युञ्ज्युः युञ्जाः युञ्जातं युञ्जात युञ्ज्यां युञ्जाव युञ्जाम। आत्मनेपदपक्षे युञ्जीत युञ्जीयातां युञ्जीरन् युञ्जीथाः युञ्जीयाथां युञ्जीध्वं युञ्जीय युञ्जीवहि युञ्जीमहि। परस्मैपदपक्षे आशीलिङि युज्यात् युज्यास्तां युज्यासुः युज्याः युज्यास्तं युज्यास्त युज्यासं युज्यास्व युज्यास्म। आत्मनेपदपक्षे युक्षीष्ट युक्षीयास्तां युक्षीरन् युक्षीष्ठाः युक्षीयास्थां युक्षीध्वं युक्षीय युक्षीवहि युक्षीमहि। लुङि परस्मैपदे अङः पक्षे अयुजत् अयुजताम् अयुजन् अयुजः अयुजतम् अयुजत अयुजम् अयुजाव अयुजाम। सिचः पक्षे अयौक्षीत् अयौक्ताम् अयौक्षुः अयौक्षीः अयौक्तम् अयौक्त अयौक्षम् अयौक्ष्व अयौक्ष्म। आत्मनेपदपक्षे अयुक्त अयुक्षाताम् अयुक्षत अयुक्थाः अयुक्षाथाम् अयुग्ध्वम् अयुक्षि अयुक्ष्वहि अयुक्ष्महि। लृङि परस्मैपदपक्षे अयोक्ष्यत् अयोक्ष्यताम् अयोक्ष्यन् अयोक्ष्यः अयोक्ष्यतम् अयोक्ष्यत अयोक्ष्यम् अयोक्ष्याव अयोक्ष्याम। आत्मनेपदपक्षे अयोक्ष्यत अयोक्ष्येताम् अयोक्ष्यन्त अयोक्ष्यथाः अयोक्ष्येथाम् अयोक्ष्यध्वम् अयोक्ष्ये अयोक्ष्यावहि अयोक्ष्यामहि इति इमानि रूपाणि अत्र भवन्ति। धातुसम्बद्धानि इमानि अत्र रूपाणि भवन्ति। अस्तु, अग्रेपि सन्ति धातवः। तत्र छ्रिदिर् उच्छ्रिदिर् इति अस्य धातोः उकारस्य इतिसंज्ञा वक्ष्यते। अस्तु, योऽयम् अयं धातुः इतः आरभ्य वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
रुधादिप्रकरणस्यास्य अस्माकं क्रमे एषः प्रथमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।